स्थरे तेषां सहस्रया जने वधन्मानि तन्मसे अस्मिन् महत्यन्नवे अंतरिक्षे भवावधे नीलग्रीवाः ये वृक्षे सस्मिन्दरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया विशिखासः कवत्तिनः ये तीर्थानि प्रदन्ति सुकावन्तानि संगिनः य एतावन्तश्च भूयागोंसश्चर्त्राविजस्थरे तेषां सहस्रया जने वधन्मानि तन्मसे नमो तीर्थशोर्ध्वास्तेभ्यो नमस्ते नामृडयन्तु ते यद्विस्मायश्च नात्वेष्टिदं वाचं भेदधामि त्र्यम्बकं पुष्टिवर्धनौ उर्वारुकरुद्राय नमो अस्तु ये ते सहस्रमयितं पाशावृत्यावर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा तेनान्नेन आयुः वरलहर